श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम् प्रारंभ। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्त भूतानामादिभूताय भूभृते अनेकरूप रूपाय विष्णवे प्रभविष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन्स्तवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः। नारसिंहो वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरोध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षपितर्दनः। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठप्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अह संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धि सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्य समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः। अमृतशाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भुक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः। अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् मे आत्मा महद्रिदृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिर्दमनोहंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभसुतपः पद्मनाभ प्रजापतिः अमृत्यो सर्वदृक्स्युः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरु तमो धाम सत्य सत्य पराक्रमः भूत निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधीः। अग्रणिर्ग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्
आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचि सिद्धार्थसिद्धसङ्कल्प सिद्धिदः सिद्धिसाधना वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नवशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपान्निधीरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तार्णस्तारः शूरशौर्यजनेश्वरः अनुकूलशतावर्त पद्मे पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीम समयज्ञ हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हि तुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्भवक्षोभणो देवो श्रीगर्भपरमेश्वरः कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थानस्थानदो द्रोह परहृदि परमस्पष्टस्तुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयोनयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवपृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुदक्षजः ऋतुः सुदर्शनः कालपरिमिष्टि परिग्रह उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयुपो महामखः नक्षत्रनिवीर्नक्षत्री क्षमक्षामसमीहनः यज्ञयुजो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तीनिमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिरुगुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भुविदक्षिणः सोम्पो मृतपस्सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्ह सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो वेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदासङ्गो जितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधो आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो दर्वप्रदः दिविस्पृक्सर्वदृग्व्यासो वाचस्पतिरोनिजः त्रिसामासामगस्साम निर्वाणं भेषजंशत् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गुप्ता वृषभाक्ष वृषप्रियः अनिर्वर्ति निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिश्चन्न संशयः उदीर्णः सर्वतश्चक्षुरणीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो पतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरीश्वरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः कामदेवः कामपाल कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरवणन्तो धनञ्जयः
ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतार्णप्रियः पूर्णपूरयित्वा पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासस्वयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दत्तो दुर्धरोता पराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्ति शताननः एकोनैकस्सवः किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो कृताशिरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजोधन्य सत्यमेधाधराधरः तेजोर्षोदितिधरः सर्वशस्त्रवृतांवरः प्रग्रहो निग्रहो वेदोणैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्वो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दो रक्षोभ्य सर्ववागीश्वरेश्वरः महारुद्रो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्द पर्जन्यः पावनोऽन्यः अमृताशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुजत् शत्रुतापनः न्यग्रोदोदुम्बरोषतश्चाणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजिह्वः सप्तैदा सप्तवाहनः अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अणुर्वत्कुशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रियप्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत भुग्विभुः रविर्विरोचनः सूर्य सवितारविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विन्नस्तवि सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिरप्रियः स्वस्तिदः स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्री विक्रम्योर्जितशासन शब्दातिक शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिनांवरः विद्वत्तमो वितवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मी सूरोरुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवप्पनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकीचक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षभ्यः सर्वप्रहरणायुधः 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 ॐ नमः इति। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्हिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। हरि ओम तत्सदिति। श्रीमहाभारते शतसहस्रयां संहितायां वैयासिक्यामानुशासनिके पर्वणि
भीष्म युधिष्ठिर संवादे श्री विष्णोर्दिव्य सहस्रनाम स्तोत्रम हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत श्री कृष्ण चरणार्पणमस्तु श्री गुरु चरणार्पणमस्तु। ओम